अनेन ज्ञायते तत्र संस्कृते प्रभूताः शब्दाः विद्यन्ते, अपूर्वः शब्दराशिः विद्यते इति. न केवलं शब्दराशिः, संस्कृते तु अस्माकं प्राचीनभारतस्य समग्र इतिहासः, अस्माकं भारतीयसंस्कृतिः, सर्वापि संस्कृते एव निहिता अस्ति. परन्तु संस्कृतमिव अन्यापि एका प्राचीनभाषा अस्ति, पालिभाषा. पालिभाषा एकस्मिन् समये भारतराष्ट्रे सम्यक् रूपेण पारम्परिकपद्धत्या पालिभाषायाः पठनपाठनं भवति स्म भारते. परन्तु तादृशी स्थितिः अद्य पालिभाषायाः किमर्थम् न दृश्यते? एवं प्राकृतभाषा अपि अत्र प्रयोगं भवति. तमिळ्भाषाभिरपि विपुलं वाङ्मयं विरचितं. प्राकृतभाषा अपि नानाभेदा, तत्र क्षेत्रभेदेन मागधी इति तर्हि मगधदेशस्य यत् प्राकृतं, तत् प्राकृतं मागधी इत्युक्ते अर्धमागधी इति, शौरसेनी महाराष्ट्री महाराष्ट्राश्रयां भाषां प्रकृष्टं प्राकृतं विदुः इति उच्यते. सत्यं. तत्र प्राकृतवाङ्मयम् अतीव विशालम्, एवमेव पालिवाङ्मयमपि अतीव विशालं. तर्हि काले काले पालिभाषायाः प्रयोगोपि अत्र प्रचुरः आसीत्, प्राकृतभाषाणामपि प्रयोगः अत्र प्रचुरः आसीत्. परन्तु तदनन्तरं तद्धर्मावलम्बिभिः, यैः प्रथमं प्राकृतं समाश्रितं, जैनधर्मावलम्बी विशेषतः पालिभाषा समाश्रिता बौद्धैः प्रमुखतः, तर्हि तैरपि कालान्तरे संस्कृतमेव समाश्रितं. तैः विपुलं वाङ्मयं संस्कृतेन परिचितं. भगवता बुद्धेन पालिभाषा प्रयोगः कृतः, माने पङ्क्तिबुद्धवतनं पाली. सत्यम्. एव तथापि अत्र बुद्धवचनं अनादृत्यापि बौद्धैः संस्कृतप्रयोगः कृतः. तथैव भवति, जैनैरपि तथा कृतमस्ति. तथा संस्कृतस्य तथा प्रभुत्वं, तथा आकर्षणम् तादृशं. भवताम् अभिप्राये पुनः पाली, यथा संस्कृतस्य अद्य विकासः अस्ति, प्राचुर्यम् अपि दृश्यते, तथा पालिभाषया अपि भवेत् वा भारतराष्ट्रे, अथवा अपेक्षा नास्ति वा? अपेक्षा तस्य पालिभाषा अभिज्ञाः अल्पीयांसा एव, प्राकृतभाषा अभिज्ञा अपि अल्पीयांसा. तर्हि मम विचारे अहम् एवं चिन्तयामि, पालिभाषा अपि अस्मदीया एव भाषा. अस्मदीया. यदि अन्यराष्ट्रेषु तस्याः भाषायाः विकासः भवति, किमर्थं वयं तां भाषां त्यक्तवन्तः इति? तत्र कालप्रभावः एव एषः. यथा संस्कृतं जनेभ्यः यथा अरोचत रोचते च, तथा पालिभाषा नैव, प्राकृतभाषाः अपि नैव इति तु मन्ये स्वीकर्तव्यमेव स्यात्. यद्यपि अस्माकं प्रियम् इदं नास्ति, परन्तु वज्जालग्ये उक्तम् अमयं पाय्य कव्वं पडिवुं सोवुं ये जानन्ति इति. प्राकृतकाव्यानां तत्र महान् प्रभावः आसीत्. तत्र सर्वेपि संस्कृत आलङ्कारिकाः प्राकृतकाव्ये काव्येभ्यः एव उदाहरणरूपेण दत्तवन्तः. तत्र संस्कृत नाट्यकृतिषु अपि प्राकृतभाषाप्रयोगः, तत्र नानाप्राकृतरूपाणि तत्र स्वीकृतानि सन्ति. सत्यं. परन्तु अद्यत्वे तु छाया इति रूपेण प्रथमं यत् तत्र यत् पालिवाक्यानि सन्ति अथवा प्राकृतवाक्यानि सन्ति, तेषां ते तानि वाक्यानि संस्कृतरूपताम् आपाद्य जनाः तानि वाक्यानि पाठयन्ति, पठन्ति वा. परन्तु कदा कदाचित् पाली प्राकृतशब्दानां संस्कृतीकरणं न तथा सुकरं, यतोहि तासां भाषाणां काश्चन शब्दाः सन्ति, तत्र केचन शब्दाः मया तादृशाः दृष्टाः. उदाहरणार्थम् एसि कट्टा इति तु, तर्हि वयं संस्कृते ऐर्षि कष्टा इष्टितः इति वयं कुर्मः चेत् तत् न भवति. तत्र एकं सम्यक् समीचीनम् उदाहरणम् अहं ददामि, प्रसिद्धमपि, अत्ता यत्त निमज्जयि इति कश्चन श्लोकः अस्ति. तत्र अत्ता इति शब्दस्य
संस्कृत छायायां श्वश्रु श्वश्रुत्र निमज्जति यद्यपि तत्र संयोगः नास्ति एव परन्तु अत्त इत्युक्ते श्वश्रु इति अर्थः तु अस्ति एव अत्त शब्दः तेलुगुभाषायाम् अध्यापयम् अत्त इति अध्यापयं वदामः श्वश्रु इति अर्थे अनेन ज्ञायते यत् अत्त शब्दः सम्यक् रूपेण तासु भाषासु तेलुगु तमिळुभाषासु प्रयुज्यमान आसीत् तत् समशब्दः छायाकरण केवलं छायायाः सम्पादनार्थं श्वश्रु इति शब्दः प्रयुक्तः मन्ये तत्र यथा तथरूपेण पालिप्राकृतशब्दः अपि अस्माभिः ग्राह्यः पठितव्याः इति चिन्तयामि सर्वदा छाया न समीचीना इति अहं चिन्तयामि परन्तु यदि संस्कृतपठनेपि जनानाम् उत्साहः मन्दः तर्हि आसां भाषाणां यानि अध्ययने स तु मन्दतरा एव अतः यादृशी स्थितिः परन्तु संस्कृतस्य मनसि कृत्य यदि संस्कृतस्यैव प्रचारः प्रथमं भवतु तदनन्तरं यदि पालिप्राकृतविषयेपि वयं चिन्तयिष्यामः तत्र तु संस्कृतसाहित्ये भवतां तु महता कालात् भवतां प्रभूतः प्रयासः प्रचलत्येव भवन्तः नानाग्रन्थरचनां कृतवन्तः संस्कृतक्षेत्रे प्रविश्य भवन्तः संस्कृतमातुः सेवां सम्यक् रूपेण सम्पादितवन्तः निश्चप्रचमेव न केवलं सामान्यरूपेण काव्यनाटकानि भवद्भिः विरचितानि परन्तु भवद्भिः अभिनवाः केचन प्रयोगाः अपि कृताः इति मया श्रुतं भवद्भिः संस्कृतसाहित्ये के अभिनवाः प्रयोगाः कृताः तत्र तेषु प्रथमं तावत् पत्रकाव्यमिति पत्रकाव्यं तत्र मम इयं प्रवृत्तिः यत् ये मे सुहृदः बान्धवाः संस्कृतेन मने पत्राणि प्रेषयितुं शक्ताः तानहं संस्कृतेनैव पत्राणि प्रेषयामि ये तत्र संस्कृतपद्यैः प्रेषयितुं शक्ताः प्रेषयितुं शक्ता इति न तु प्रेषयेयुः परन्तु तत्र तेषाम् अभिरुचिः प्रवृत्तिः तानहं संस्कृतपद्यैरेव पत्राणि प्रेषयामि तत्र मनसि अयं मम विचारः उदितः तानि सर्वाणि पत्राणि यानि मया पद्यैर्विरचितानि तानि मया एकत्र सङ्कलयितव्यानि तत्र वर्षदशकानि व्यतीतानि नाना तानि तानि पत्राणि प्रेषयतु मम गद्येन भूयांशपत्राणि प्रेषितानि परन्तु तेषां सर्वेषामपि सङ्कलनं प्रतिलिपीकरणं न सुकरमासीत् अतः तत् परिहाय केवलं यानि पत्राणि मया तान् सुहृदः बान्धवान् वा संस्कृतपद्यैः प्रेषितानि तर्हि प्रेषणात् पूर्वं तेषां प्रतिलिपिः कृता तानि पत्राणि च तासु सञ्चिकासु स्थापितानि महान् कालखण्डौ व्यतीतः तर्हि तेषां पत्राणां पद्यमयानामपि यदि सङ्कलनं सुकरन्नासीत् ताभ्यः सञ्चिकाभ्यः उद्धृत्य तानि पत्राणि मया सङ्ग्रहीतव्यान्य आसन् तत्सर्वमपि मया कृतं तर्हि कालविभाजनद्वारा यानि तानि एकत्र स्थापितानि तर्हि तानि च पत्रकाव्यरूपेण पत्रकाव्यशीर्षकेण भागद्वयेन मया प्रकाशितानि तत्र पञ्चशतोत्तरसहस्रत्रयपद्यानि बहूनि पद्यानि 3500 तत्र नानाविषयाः मया स्पृष्टाः न केवलम् अभिनन्दनाद्येव अपि तु तत्र शास्त्रचिन्ता अपि खिल शास्त्रचिन्ता तर्हि यदा कानिचन पत्राणि तु मन्ये दशोत्तरशतपद्यपरिमितानि पत्राणि तु खण्डकाव्यरूपाण्येव अद्यत्वे पत्र
पत्राण्येव न लिख्यन्ति जनैः अद्य तु केवलं सर्वदा ईमेल् द्वारा पत्राणि प्रेष्यन्ते परन्तु पूर्वं तादृशी पद्धत्या आसीत् तेषां सर्वेषां सङ्कलनं सुकरं नासीत् तर्हि तथापि मया कृतं तत् तर्हि मन्ये अधिकांशतः एषः एव ग्रन्थः वा अयं द्वितीयभागः अयं ततः प्रथमो भागः एवं भागद्वयेन तानि पत्राणि अत्र प्रकाशितानि महान् सन्तोषेण तत्र मुखपृष्ठे प्रथमभागस्य मया पद्यमितं स्थापितं प्रियाः संस्कृतरसिकाः प्रणतिपुरस्सरं निवेदये यदिदं काव्यम् उद्घाटयन् मम मनोगतसूक्ष्मभावान् उद्घाटयन् इति उद्घाटयत् इति मकारसंयोगेन तत्र नकारः उद्घाटयन् इति कदाचित् कश्चित् शङ्केत कथम् उद्घाटयन् इति पुंसि प्रयोग इति नैवं तत्र यदिदं काव्यम् उद्घाटयन् उद्घाटयन् मम इति उद्घाटयत् तर्हि तकारस्य नकारः तर्हि उद्घाटयत् इत्येव परन्तु सन्धिवशात् अत्र नकारः सत्यं सत्यम् उद्घाटयन् मम मन्ये मन्ये भवन्तः एतादृश अर्थात् ज्ञात्वा एव एतादृशचमत्कारं कृतवन्तः भवन्तः बहुवर्षपर्यन्तं दिल्लीविश्वविद्यालये प्राध्यापकाः आसन् तर्हि तत्र भवतां विशेषज्ञता कस्मिन् विषये आसीत् अहं तु व्याकरणमेव अध्यजीकपं तत्र स एव विषयः मम कृते निर्धारितो अभूत् नानाकाव्यानां रचयित्रापि मया नावसरो लब्धः काव्याध्यापनस्य इति कदाचित् विचित्रमेव भवति जीवने तत् समीचीनं प्रथमे विद्वांसः वैयाकरणः तत्र अत्र एकं संस्मरणमपि समुपस्थापयामि यत् अस्माकं सहयोगी कश्चन आसीत् चन्द्रभानुगुप्ता इति तद् हिन्दुमहाविद्यालये सः संस्कृतप्राध्यापकः सोपि विश्वविद्यालये कक्षां अध्यापयति स्म श्रीहर्षस्य नैषधीयचरितं तस्याध्यापनविषयः तदा दिसम्बर्मासः आसीत् तस्य नियुक्तिः साकेतमहाविद्यालये फैजाबाद् इति तदानीं जायमाने स्थाने प्राचार्यरूपेण सञ्जातः तत्र स तत्र गतः तदा तदानीन्तनान् अध्यक्षान् संस्कृतविभागाध्यक्षान् नरेन्द्रनाथ चौधरी महाभागान् अहम् उपसन्नः मया उक्तञ्च चन्द्रभानुगुप्तमहोदयः नैषधीयचरितम् अध्यापयति स्म यदि भवन्तः अनुमन्येरन् तर्हि तत्स्थाने अहं नैषधीयचरितं यदि अध्यापयेयं तर्हि मम कृते महान् प्रमोदः स्यात् तर्हि चिन्ताचान्तचैतोभिः हू विल् टीच् वाक्यपदीया को नाम वाक्यपदीयम् अध्यापयिष्यति मया उक्तं वाक्यपदीयम् अथवा व्याकरणम् अहमेव अध्यापयिष्यामि परन्तु तत्सहकारेण एक्स्ट्रा क्लास् इति रूपेण अहम् इदं नैषधीयचरितमपि अध्यापयितुम् इच्छामि तर्हि तेन आमूलचूलमः अवलोकितः कीदृशोऽयं जनः यद् अध्यापनीयं भवति तदपि न अध्यापयन्ति जनाः अयं पुनः अतिरिक्तमपि अध्यापनं कर्तुम् इच्छति तर्हि अतिरिक्तरूपेण अध्यापनं भवतु तर्हि मया तत्र मया एकः नवीनः प्रयोगः कृतः तत् अभिनयरूपेण साभिनयं पद्यानि मया व्याख्यातानि यथा तत्र प्रसङ्गः हंसस्य हंसो गृहीतः
स्वर्णमयः हंसः गृहीतः नलेन महाराजेन तदा तेन विलापगिरः प्रसिद्धः अचरप्रसूतिः वरडा तपस्विनी गतिस्तयोरेषजनस्तमर्दयन्नहो विधे त्वां करुणा ऋणद्धिनो इति तदा तद्वचः श्रुत्वा साश्रुमुखः महाराजः सञ्जातः तेन च हंसः परित्यक्तः गच्छति तेन यदुक्तं तन्मया एवं तत्र शनैः शनैः एवं पद्यमुच्चार्य तत् प्रकटितम् रूपमदर्शि धृतोऽसि यदर्थं गच्छ यथेच्छ मथेत्यभिधाय हंसः गतः उड्डीनः तस्य उड्डयनं तत्र पद्यप्रस्तुतरूपेण मया तथा उपस्थापितं गच्छ यथेच्छ मथेत्यभिधाय एवं तथा पद्यानि अस्माभिः उच्चारणीयानि येन जनानां रुचिः तदुच्चारणे प्रवर्तेत प्रवर्धेत च यथा कालिदासस्य पद्यं कालिदासः तु कविताकामिनी विलासः वैदर्भीरीतिः प्रायः तेन समाश्रिता परन्तु दृश्यानुरूपेण या रीतिः समुचिता यदि गौडीरीतिः समुचिता तर्हि गौडीमपि स कदाचित् समाश्रयति तेन च तद्दृश्यवर्णं प्रभावविशेषं कमपि जनयति यथा रेवां द्रक्षस्युपलविषमे विन्ध्यपादे विशीर्णाम् अत्र रेवां द्रक्षसि द्रक्षसि इति कृष्णपदप्रयोगः तत्र संयोगबहुलप्रयोगः द्रक्षसि दकार दकार ककार ककारसंयोग यकारसंयोग रेवां द्रक्षस्युपलविषमे विन्ध्यपादे विशीर्णां भक्तिच्छेदैरपि विरचितां भूतिमङ्गे गजस्य तत्र जलस्य अयं स्वभावः इयं प्रकृतिः यदा तस्य जलस्य सङ्घटनं भवति पाषाणादिभिः ततः जलं परावर्तते ततः पुनः सङ्घटनं तस्य प्रारब्धं भवति अतः प्रथमं सङ्घर्षः तदनन्तरं सङ्घर्षनिवृत्तिः तदनं पुनः सङ्घर्षः पुनः निवृत्तिः तदा जलं सामान्यरूपेण प्रवहति रेवां द्रक्षस्युपलविषमे विन्ध्यपादे विशीर्णां पुनः अत्र विन्ध्यपादे पुनः सङ्घटनं भक्तिच्छेदैरपि विरचितां भूतिमङ्गे गजस्य एवं रूपेण यदि पद्यानि व्याख्यातानि भवन्ति तर्हि महानानन्दः भवति छात्रेषु अपि एवम् एवमेव तत्र मया तदर्थमेव वदन्ति भक्तिरेव हि तज्जाड्यं यत्र श्रोत्रा न बुध्यते यदा अहं बेल्जियं देशे आसं तत्रापि मया वर्षं यावद् अध्यापितं तत्र तत्रापि मया अयं प्रयोगः समाश्रितः यस्साभिनयं तत्र मया काव्यग्रन्थः पाठितः तत्र मम कक्षायाम् एका कन्यका आसीत् सा तु सूक्ष्मतया मद्वचः शृणोति स्म अन्येभ्यः छात्रेभ्यः सा पृथगेव दृश्यते स्म तद्विषये यदा मया जिज्ञासा प्रवर्तिता तदा मया ज्ञातं या सा बेल्जियं देशस्य प्रमुखा नृत्याङ्गना बेली डान्सर् इति तस्याः संस्कृते अभिरुचिः अतः संस्कृताध्ययनं प्रति सा प्रवृत्ता तर्हि तादृक् भवत्येव तत्र मया अभिज्ञानशाकुन्तलं पाठितं तदा तत्र पद्यमिदं तद् तर्हि पद्यात् पूर्वं दुर्वाससः समागमः तर्हि स्वस्य आगमनस्य सूचनां स इत्थं प्रददाति अयमहं भोः अच्छा तच्छ्रुत्वा प्रियं वदाः अतिथिन्यामिव निवेदितम्
यानी पूर्व काले पि यथा अद्यत्वे पि द्वारघंटिका निनादः भवति एवं पूर्वमपि स्वस्य आगमनस्य सूचना प्रदीयते स्म न हि कश्चित् अकस्मादेव कस्यचित् गृहे प्रविशति स्म यत्र अयमहं भोः प्रियम्बदाः अतिथीनाम विनिवेदितं तथापि शकुन्तला तथा दुष्यंत स्मृतौ निमग्नाय यथा तया तद्वचः न श्रुतम् तत् दृष्ट्वा दुर्वासः क्रोधवशं गतः आह अतिथिपरिभाविनी विचिन्तयन्ती यमनन्यमानस तपोधनं वेत्सिनमाम् उपस्थितम् आह अतिथिपरिभाविनी विचिन्तयन्ती यमनन्यमानस तपोधनं वेत्सिनमाम् उपस्थितम् स्मरिष्यति त्वां न स बोधितोऽपि सन् कथां प्रमत्त प्रथमं कृतामि तर्हि तदा प्रियम्बदा अतीव चिन्तिता सञ्जाता अहो किमिदं अभिशप्ता इयं शकुन्तला इति तर्हि सा तं ऋषिं मन्ये तस्य शापमोक्षं प्रार्थितवती तदा तेन उक्तं मन्ये धृतिर्जनस्य प्रथमोपराधो मर्षणीय इति एवं सा उक्तवती तदा तत्र ऋषिणा उक्तं न मे पतनमन्यथा भवितुमर्हति न मे न इदं तावत् पठनं न मे वचनमन्यथा भवितुमर्हति न मे वचनमन्यथा भवितुमर्हति यद्मया उक्तं तदुक्तमेव तच्चरितार्थमेव भविष्यति यथा वा तथा वा भवतु न मे वचनमन्यथा भवितुमर्हति इति मन्ये तमेव वचनमन्यथा भवितुमर्हति इति मन्त्रयमाण एव अन्तर्हितः तत्र किञ्चित् अन्यदस्ति सम्प्रति न स्मरामि इति शाकुन्तलमस्ति भवतु वक्ष्यामि तर्हि एवं कृत्वा यदि अस्माभिः पाठ्यते तर्हि छात्राणां तत्र अभिरुचिः सञ्जायते एवमेव कदाचित् मया यदा व्याकरणमपि अत्र अध्याप्यते स्म तथापि तत्रापि मया तादृशी रीतिसमाश्रिता अभवत् येन जनानां छात्राणां विशेषतः व्याकरणे च अभिरुचिः सञ्जाता अन्यथा तु व्याकरणविषये एवं कथयन्ति जनाः यत् व्याकरणं क्लिष्टमिति सत्यं न केवलम् अद्यत्वे पुरापि एतादृशी स्थितिः आसीदेव यथा कृच्छगहनयोः कषः इति पाणिनिसूत्रं तत्र कषधातोः क्तप्रत्यये सति यदि कृच्छ्रञ्च गहनञ्च इत्यर्थः तर्हि तत्र इडागमो नास्ति कष्टमिति रूपं यदा कृच्छ्र गहने इति नार्थः अन्योर्थः तत्र इडागमः यथा कषितं सुवर्णं तत्र कष्टशब्दस्य उदाहरणं न्यासकारः इत्थं प्रस्तौति कष्टं व्याकरणं कष्टतराणि सामानि कष्टं व्याकरणं तदापि व्याकरणं कष्टमासीदेव तर्हि एवं स्थितावपि व्याकरणं प्रति छात्राणां महान् उत्साहः आसीत् तदानीं तु छात्रसङ्ख्या बह्वी आसीत् विश्वविद्यालये तत्र प्रत्येकं वर्षे तत्र शतं छात्राः आसन् तत्र षड् विषयाः विकल्परूपेण तत्र समाश्रिताः विश्वविद्यालयेन तत्र वेदविषयः साहित्यविषयः धर्मशास्त्रविषयः अभिलेखशास्त्रविषयः एवं कृत्वा तर्हि व्याकरणविषयेपि तत्र अहम् अवश्यमेव भवादृशानाम् आचार्याणाम् अध्यापने विद्यमाने सति यदि भवादृशानाम् आचार्याणाम् अध्यापन
भाग्यं प्राप्यते केनापि छात्रेण अवश्यमेव व्याकरणमपि रुचिकरं भविष्यति इति मन्ये. तर्हि तत्र व्याकरणविषये मन्ये सप्ततिः छात्राः, त्रिंशत् छात्राश्च पञ्चसु अन्येषु विषयेषु. व्याकरणविषये तादृशी स्थितिः मम काले. सम्प्रति तु विपरीतमेव परिलक्षते. तत्र व्याकरणात् उद्विजन्ते जनाः. तत्र अध्यापनमेव तत्र कारणताम् इयर्ते, हेतुत्वम् इयर्ते. अध्यापनेन अध्यापनेन तत्र गुरुणा तथा अध्यापयितव्यं यथा तत्र छात्राणां रुचिः सञ्जायेत वर्धेत च, न केवलमिदमेव. तत्र केतत् परिहासादिपि रपि तत्कर्ते तच्छक्यते कर्तुं. यथा मया तत्र पचति ओदनं, पचति कः पचति, देवतः पचति. तदा मया परिहासमुखेन इदम् उक्तं, व्याकरणे सर्वं कार्यमपि देवदत्त एव करोति. छात्राः साट्टहासं प्रहसिताः. भवता पूर्वमुक्तम् आसीत् यत् भवद्भिः पत्रकाव्यमिति एकं सुन्दरम् अभिनवं काव्यं विरचितम्. एषः वस्तुतः नूतनप्रयोगः संस्कृतसाहित्ये इति अहं चिन्तयामि. तथा तथाविध अभिनवाः प्रयोगाः अन्येपि भवद्भिः कृताः किम्? एवं कृताः एव. तत्र तेषु प्रयोगेषु विशेषोल्लेखनीयः अस्ति मम आत्मकथाग्रन्थः. भागद्वयेन स प्रकाशितः. भागद्वये संहत्य सन्ति पञ्चाशदुत्तरषट्शतपृष्ठानि. तत्र मम जीवने नानाघटनाः तादृशसञ्जाताः, संवृत्ताः, यद्विषये मया चिन्तितमपि नास्ति. अत एव कालिदासी या पङ्क्तिरेव मया अस्य आत्मकथाग्रन्थस्य शीर्षकरूपेण उपात्ता. सुप्रसिद्धेयमुक्तिः संस्कृतवाङ्मये, अघटितघटितं घटयति, सुघटितघटितानि दुर्घटीकुरुते, विधिरेव तानि घटयति यानि पुमान् नैव चिन्तयति. तर्हि तद्घटनाचक्रं यद् मदीयजीवने अघटत तदुपलक्ष्यैव मम एतद् ग्रन्थशीर्षकरूपेण अस्याः पङ्क्तेः कालिदासीया इयं पङ्क्तिः अभिज्ञानशाकुन्तलस्य प्रारम्भ एव. तत्र महाकविना इयमुपन्यस्य तामेव शीर्षकरूपेण अहम् उपादामि. तस्य ग्रन्थस्य नाम किं भवता? भवितव्यानां द्वाराणि भवन्ति सर्वत्र. ओ, भवितव्यानां द्वाराणि भवन्ति सर्वत्र. तु संस्कृतवाङ्मये इदं प्रथमा इयम् आत्मकथा. एषा आत्मकथा, एषा आत्मकथा एवं तथा सुदीर्घा सुविस्तृता. तत्र तद्विषये मया यदुक्तं ततः यद्वा प्रकाशितं ततः किञ्चित् पठामि. तत् यदा प्रथमभागः प्रकाशितः तदा अहं चतुरशीतिवर्षः आसम्. ग्रन्थकर्ता सम्प्रति चतुरशीतिवर्षः. तस्मिन् महति कालखण्डे नानादेशास्तेन गमिकर्मी कृताः. दृष्टानि तत्तद्देशीयानि नानानगराणि, तत्रत्यानि च नानास्थलानि. दिष्टास्तत्रत्याः शास्त्रपरपारदृश्वानौ ज्ञानवृद्धाः, वयोवृद्धाः, धर्मवृद्धाश्च वित्पत्तल्लजाः, प्रवर्तिता च सुचिरं तैश्चर्चा तेषु तेषु विषयेषु. दृष्टाश्च शारदा अपि तत्तच्छास्त्रविशारदास्तच्छिष्याः. तस्य सर्वस्य स्मृति ततयोहमहिमिकया प्रादुष्यन्ते तस्य मानसे. यावत्ताः न विलोपं यान्ति तावत्ताः लिपिबद्धतां नेयः इति धीरेव तम् आत्मकथा प्रणयने प्रेरितवती. आत्मकथेति कश्चन नूतनो रचनाप्रकारः. अत्र कथाकारः
स्वयमेव कथायाः प्रमुखं पात्रम्.